श्रीराधाकृपाकटाक्षस्तोत्रम् मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन्ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजाविरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी
व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तु ते। अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं। भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं। राकायां च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं। यं यं कामयते कामं तं तं ताप्नोति साधकः। राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात्। उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात्। वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां। तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं। नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते
सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनुपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायां च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे
मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनं मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषः वभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजाविरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव
तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यञ्च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषः वभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मनाशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं राकायां च शीताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते
कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनुपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मनाशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः
निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मनाशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके
राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत्। ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां। तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं। नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतसातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन्ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्चजा वरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनं मखेश्वरि क्रियेश्वरि स्वधेश्वरि सुरेश्वरि त्रिवेदभारतीश्वरि प्रमाणशासनेश्वरि रमेश्वरि क्षमेश्वरि प्रमोदकाननेश्वरि ब्रजेश्वरि ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायां च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनं सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनं नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनुपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजाविरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये
कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषः वभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजाविरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं
यं यं कामयते कामं तं तं ताप्नोति साधकः। राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात्। उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात्। वाक्सिद्धिं च तथा लभेत्। ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकाम्। तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं। येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम्। नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः। अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी। ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरीवितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसिह मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत्
समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजा वरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मणासनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्नेनाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससभ्रमं द्रगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
अशेषः वभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भसुस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरीतरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललन् ललन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करेन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मनाशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनं भवेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तं तं ताप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यन्ति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेश्यं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। श्री राधा कृपा कटाक्ष स्तोत्रम संपूर्णम। आज भगवती राजराजेश्वरी राधा अष्टमी के दिन आप यह स्तोत्र श्रवण करें, आपके समस्त दुख दूर होंगे एवं सफलता प्राप्त होगी। यदि हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। जय श्री राधे।